स्वादुः पूजा महोत्सवः यतो मृतरसास्वादम् अश्रुण्यपि तदत्यलम् व्यापाराः सिद्धिदाः सर्वे ये त्वत्पूजापुरः सराः भक्तानां त्वन्मयाः सर्वे स्वयं सिद्धय एव ते सर्वदा सर्वभावेषु युगपत् सर्वरूपिणं त्वामर्चयन्त्य विश्रान्तं ये ममैते धि देवता ध्यानायासतिरसार सिद्धस्त्वत्स्पर्शनोत्सवः पूजाविधिरिति ख्यातः भक्तानां स सदास्तु मे भक्तानां समतासार विश्ववत्समयः सदा त्वद्भावरसवियुष रसेनैषां सदा ब्रह्मादीनामपि शास्ते ते च सौभाग्यभागिनः येषां स्वप्नेऽपि मोहेऽपि स्थितस्त्वत्पूजनोत्सवः जपतां जोभतां स्नातां ध्यायतां न च केवलं भक्तानां भवदभ्यर्चाम् अहो यावत् यदा तदा सततं
Ucyate. Namaste Bhyo Vibho Yesham Bhakti Piyushavarina Pujyanyeva Bhavante Tvat Pujo Swadu bhakti rasa swad stabdhi bhuta manaschyutam shambho tvameva nanitah pujanam kila bhajanam Paripurnani Shuddhani Bhakti Mante Sthirani Cha Bhavat Puja Vidhau Nath Sadhanani Bhavan Sada murta da murta dva bhavadyat vapya bhavatah uttheyan me prashastasya bhavat puja Bhavat Puja Mahotsavah Bhavat Puja Thank you.